ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। ॐ सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। ॐ श्री सद्गुरुभ्यो नमः। ॐ ध्यायामि चिन्मयानन्दं गुरुदेवं महामतिं प्रेमपूर्णं क्रियाशीलं सदा लोकहिते रतं कृपालुं सुन्दराकारं समर्थं सत्यदर्शिनं वाचा तत्त्वप्रकाशिन्या शोकमोहविनाशिनम्। ॐ श्री चिन्मय सद्गुरवे नमः। श्रीकृष्ण शरणं मम। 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 शरणं मम। शरणं मम। शरणं मम। शरणं मम। श्री कृष्णचंद्र भगवान की जय। Hari Om, a warm welcome. As always, we will continue with Dhyana Shloka, previous days and today's. Om Yam Brahma Varunendra Rudra Marutah स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तन्न विदुःसुरासुरगणाः देवाय तस्मै नमः। देवाय तस्मै नमः। ॐ श्री परमात्मने नमः। अथैकादशोऽध्यायः। दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखं दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः। तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तमनेकधा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा। ततः स विस्मयाविष्टः हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत। अर्जुन उवाच, पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्माणमीशं कमलासनस्थं ऋषींश्च सर्वानुरगांश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तन्न मध्यन्न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप। किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्ष्यं समन्तात् दीप्तानलार्कद्युतिमप्रमेयम्। त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे। Please repeat from here. अनादिमध्यान्तमनन्तवीर्यम् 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 अनन्तबाहुं शशिसूर्यनेत्रम् अनन्तबाहुं शशिसूर्यनेत्रम् अनन्तबाहुं शशिसूर्यनेत्रम् पश्यामि त्वां दीप्तहुताशवक्त्रम् पश्यामि त्वां दीप्तहुताशवक्त्रम् पश्यामि त्वां दीप्तहुताशवक्त्रम् स्वतेजसा विश्वमिदन्तपन्तम् स्वतेजसा विश्वमिदन्तपन्तम् स्वतेजसा विश्वमिदन्तपन्तम् अनादिमध्यान्तमनन्तवीर्यम् अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रम् अनन्तबाहुं शशिसूर्यनेत्रम्। पश्यामि त्वां दीप्तहुताशवक्त्रम्। पश्यामि त्वां दीप्तहुताशवक्त्रम्। स्वतेजसा विश्वमिदन्तपन्तम्। स्वतेजसा विश्वमिदन्तपन्तम्। अनादिमध्यान्तमनन्तवीर्यम्। अनन्तबाहुं शशिसूर्यनेत्रम्। पश्यामि त्वां दीप्तहुताशवक्त्रम्। स्वतेजसा विश्वमिदन्तपन्तम्। अनादिमध्यान्तमनन्तवीर्यम्। अनन्तबाहुं शशिसूर्यनेत्रम्। पश्यामि त्वां दीप्तहुताशवक्त्रम्। स्वतेजसा विश्वमिदन्तपन्तम्। द्यावा पृथिव्योरिदमन्तरं हि। द्यावा पृथिव्योरिदमन्तरं हि। द्यावा पृथिव्योरिदमन्तरं हि। व्याप्तं त्वयैकेन दिशश्च सर्वाः। व्याप्तं त्वयैकेन दिशश्च सर्वाः। व्याप्तं त्वयैकेन दिशश्च सर्वाः। दृष्ट्वाद्भुतं रूपमुग्रन्थवेदम्। दृष्ट्वाद्भुतं रूपमुग्रन्थवेदम्। दृष्ट्वाद्भुतं रूपमुग्रन्थवेदम्। लोकत्रयं प्रव्यथितं महात्मन्। लोकत्रयं प्रव्यथितं महात्मन्। लोकत्रयं प्रव्यथितं महात्मन्। द्यावा पृथिव्योरिदमन्तरं हि। द्यावा पृथिव्योरिदमन्तरं हि। व्याप्तं त्वयैकेन दिशश्च सर्वाः। व्याप्तं त्वयैकेन दिशश्च सर्वाः। दृष्ट्वाद्भुतं रूपमुग्रन्थवेदम्। दृष्ट्वाद्भुतं रूपमुग्रन्थवेदम्। लोकत्रयं प्रव्यथितं महात्मन्। लोकत्रयं प्रव्यथितं महात्मन्। द्यावा पृथिव्योरिदमन्तरं हि। व्याप्तं त्वयैकेन दिशश्च सर्वाः। दृष्ट्वाद्भुतं रूपमुग्रन्थवेदम्। लोकत्रयं प्रव्यथितं महात्मन्। द्यावा पृथिव्योरिदमन्तरं हि। व्याप्तं त्वयैकेन दिशश्च सर्वाः। दृष्ट्वाद्भुतं रूपमुग्रन्थवेदम्। लोकत्रयं प्रव्यथितं महात्मन्। अमीहि त्वां सुरसङ्घा विशन्ति। अमीहि त्वां सुरसङ्घा विशन्ति। अमीहि त्वां सुरसङ्घा विशन्ति। केचिद्भीताः प्राञ्जलयो घृणन्ति। केचिद्भीताः प्राञ्जलयो गृह्णन्ति। केचिद्भीताः प्राञ्जलयो गृह्णन्ति। स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्घाः। स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्घाः। स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्घाः। स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः। स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः। स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः। आमीहि त्वां सुरसङ्घा विशन्ति। आमीहि त्वां सुरसङ्घा विशन्ति। केचिद्भीताः प्राञ्जलयो गृह्णन्ति। केचिद्भीताः प्राञ्जलयो गृह्णन्ति। स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्घाः। स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्घाः। स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः। स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः। आमीहि त्वां सुरसङ्घा विशन्ति। केचिद्भीताः प्राञ्जलयो गृह्णन्ति। स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्घाः। स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः। आमीहि त्वां सुरसङ्घा विशन्ति। केचिद्भीताः प्राञ्जलयो गृह्णन्ति। स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्घाः। स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः। रुद्रादित्या वसवो ये च साध्याः। रुद्रादित्या वसवो ये च साध्याः। रुद्रादित्या वसवो ये च साध्याः। विश्वेश्विनौ मरुतश्चोष्मपाश्च। विश्वेश्विनौ मरुतश्चोष्मपाश्च। विश्वेश्विनौ मरुतश्चोष्मपाश्च। गन्धर्वयक्षासुरसिद्धसङ्घाः। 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 वीक्षन्ते त्वां विस्मिताश्चैव सर्वे। वीक्षन्ते त्वां विस्मिताश्चैव सर्वे। वीक्षन्ते त्वां विस्मिताश्चैव सर्वे। रुद्रादित्या वसवो ये च साध्याः। रुद्रादित्या वसवो ये च साध्याः। विश्वेश्विनौ मरुतश्चोष्मपाश्च। विश्वेश्विनौ मरुतश्चोष्मपाश्च। गन्धर्वयक्षासुरसिद्धसङ्घाः। गन्धर्वयक्षासुरसिद्धसङ्घाः। वीक्षन्ते त्वां विस्मिताश्चैव सर्वे। वीक्षन्ते त्वां विस्मिताश्चैव सर्वे। रुद्रादित्या वसवो ये च साध्याः। विश्वेश्विनौ मरुतश्चोष्मपाश्च। गन्धर्वयक्षासुरसिद्धसङ्घाः। वीक्षन्ते त्वां विस्मिताश्चैव सर्वे। रुद्रादित्या वसवो ये च साध्याः। विश्वेश्विनौ मरुतश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्घाः वीक्षन्ते त्वां विस्मिताश्चैव सर्वे। रूपं महत्ते बहुवक्त्रनेत्रम्। रूपं महत्ते बहुवक्त्रनेत्रम्। रूपं महत्ते बहुवक्त्रनेत्रम्। महाबाहो बहुबाहुरुपादम्। महाबाहो बहुबाहुरुपादम्। महाबाहो बहुबाहुरुपादम्। बहूदरं बहुदंष्ट्राकरालम्। बहूदरं बहुदंष्ट्राकरालम्। बहूदरं बहुदंष्ट्राकरालम्। दृष्ट्वा लोकाः प्रव्यथितास्तथाहम्। दृष्ट्वा लोकाः प्रव्यथितास्तथाहम्। दृष्ट्वा लोकाः प्रव्यथितास्तथाहम्। रूपं महत्ते बहुवक्त्रनेत्रम्। रूपं महत्ते बहुवक्त्रनेत्रम्। महाबाहो बहुबाहुरुपादम्। महाबाहो बहुबाहुरुपादम्। बहूदरं बहुदंष्ट्राकरालम्। बहूदरं बहुदंष्ट्राकरालम्। दृष्ट्वा लोकाः प्रव्यथितास्तथाहम्। दृष्ट्वा लोकाः प्रव्यथितास्तथाहम्। रूपं महत्ते बहुवक्त्रनेत्रम्। महाबाहो बहुबाहुरुपादम्। बहूदरं बहुदंष्ट्राकरालम्। दृष्ट्वा लोकाः प्रव्यथितास्तथाहम्। रूपं महत्ते बहुवक्त्रनेत्रम्। महाबाहो बहुबाहुरुपादम्। बहूदरं बहुदंष्ट्राकरालम्। दृष्ट्वा लोकाः प्रव्यथितास्तथाहम्। नभस्पृशं दीप्तमनेकवर्णम्। नभस्पृशं दीप्तमनेकवर्णम्। नभस्पृशं दीप्तमनेकवर्णम्। व्यात्ताननं दीप्तविशालनेत्रम्। व्यात्ताननं दीप्तविशालनेत्रम्। व्यात्ताननं दीप्तविशालनेत्रम्। दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा। दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा। दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा। धृतिन्न विन्दामि शमं च विष्णो। धृतिन्न विन्दामि शमं च विष्णो। धृतिन्न विन्दामि शमं च विष्णो। नभस्पृशं दीप्तमनेकवर्णम्। नभस्पृशं दीप्तमनेकवर्णम्। व्यात्ताननं दीप्तविशालनेत्रम्। व्यात्ताननं दीप्तविशालनेत्रम्। दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा। दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा। धृतिन्न विन्दामि शमं च विष्णो। धृतिन्न विन्दामि शमं च विष्णो। नभस्पृशं दीप्तमनेकवर्णं व्यात्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा। धृतिन्न विन्दामि शमं च विष्णो। नभस्पृशं दीप्तमनेकवर्णं व्यात्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा। धृतिन्न विन्दामि शमं च विष्णो। दंष्ट्राकरालानि च ते मुखानि। दंष्ट्राकरालानि च ते मुखानि। दंष्ट्राकरालानि च ते मुखानि। दृष्ट्वैव कालानलसन्निभानि। दृष्ट्वैव कालानलसन्निभानि। दृष्ट्वैव कालानलसन्निभानि। दिशो न जाने न लभे च शर्म। दिशो न जाने न लभे च शर्म। दिशो न जाने न लभे च शर्म। प्रसीद देवेश जगन्निवास। प्रसीद देवेश जगन्निवास। प्रसीद देवेश जगन्निवास। दंष्ट्राकरालानि च ते मुखानि। दंष्ट्राकरालानि च ते मुखानि। दृष्ट्वैव कालानलसन्निभानि। दृष्ट्वैव कालानलसन्निभानि। दिशो न जाने न लभे च शर्म। दिशो न जाने न लभे च शर्म। प्रसीद देवेश जगन्निवास। प्रसीद देवेश जगन्निवास। दंष्ट्राकरालानि च ते मुखानि। दृष्ट्वैव कालानलसन्निभानि। दिशो न जाने न लभे च शर्म। प्रसीद देवेश जगन्निवास। दंष्ट्राकरालानि च ते मुखानि। दृष्ट्वैव कालानलसन्निभानि। दिशो न जाने न लभे च शर्म। प्रसीद देवेश जगन्निवास। Today's portion we will repeat together. Please join. अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदन्तपन्तम्। द्यावा पृथिव्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः। दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन्। अमीहि त्वां सुरसङ्घा विशन्ति केचिद्भीताः प्राञ्जलयो गृह्णन्ति। स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्घाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः। रुद्रादित्या वसवो ये च साध्याः विश्वेश्विनौ मरुतश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्घाः वीक्षन्ते त्वां विस्मिताश्चैव सर्वे। रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहूरुपादं बहूदरं बहुदंष्ट्राकरालं दृष्ट्वा लोकाः प्रव्यथितास्तथाहम्। नभस्पृशं दीप्तमनेकवर्णं व्यात्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णो। दंष्ट्राकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्म प्रसीद देवेश जगन्निवास। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। श्री गुरुभ्यो नमः। हरिः ॐ।